प्रीतिरतिश्च प्रभुपादभक्तिः हृष्टिश्च पुष्टिः परिवारतुष्टिः राजीवनं ते च भवेद् भवेस्मिन् आरोग्य नैरोग्य समृद्धिभिश्च प्रीतिरतिश्च प्रभुपाद भक्तिः हृष्टिश्च पुष्टिः परिवारतुष्टिः राजीवनं ते च भवेद् भवेस्मिन् ब्रह्मादयो देवगणा समस्ताः आचार्यवृन्दाः सुरवृन्दपूज्याः शास्त्राणि वेदा मुनयो यतीन्द्राः कुर्वन्तु सर्वे तव मङ्गलानि ब्रह्मादयो देवगणाः समस्ताः आचार्यवृन्दाः सुरवृन्दपूज्याः शास्त्राणि वेदाः मुनयो यतीन्द्राः कुर्वन्तु सर्वे तव मङ्गलानि अन्ते निवेदनम् अन्ते निवेद्यं चरणेषु धीमन् स्निग्धाशु दृष्टिश्च शुभाशिषोऽपि अस्मासु सर्वेषु च किङ्करेषु भवन्तु भूयो भवतां महात्मन् अन्ते निवेद्यं चरणेषु धीमन् स्निग्धाशु दृष्टिश्च शुभाशिषोऽपि अस्मासु सर्वेषु च किङ्करेषु भवन्तु भूयो भवतां महात्मन् नमामि शुक्लपादान् ओम धन्यवादाः महाभागाः। ओम धन्याः वयम् अद्य भवतां काव्यं श्रुत्वा वयमात्मानं धन्यान् मन्यामहे। इदानीम् अत्र अस्माकं यः कविक्रमः तत्र सर्वप्रथमं कुमारी श्रुति भगिनी तामहम् आह्वयामि एकेन पद्येन। श्रुतेस्तु भाषितं श्रुत्वा मनोमुच्यते नृणाम् काव्यज्ञां दिव्यभासां च साम्प्रतं विनिवेदये। श्रुति भगिनी आह्वयामि, सा कृपया स्वकाव्यपाठमत्र अत्र प्रस्तुति। नमो नमः। बहु धन्यवादाः यत् एवं स्वागतं कृतं भवद्भिः। सर्वप्रथमं श्री रमाकान्त शुक्लवर्येभ्यः गुरुवर्येभ्यः प्रणामाः। तेभ्यः जन्मदिनस्य हार्दाः शुभकामनाः अहं ददामि। आचार्याः सदैव अस्मादृशान् नवकवीन् प्रोत्साहयन्ति, अतः अस्माकमपि मनस्सु महान् उत्साहः वर्तते तेषां जन्मदिने निमित्तम्। अधुना अद्य तेन निमित्तेन अत्र आहूतास्मि इति कृत्वा वैदिकगणमपि अहं धन्यवादान् निवेदयामि। तथा च मम काव्यपाठमधुना आरभे। अद्य अहं पाण्डवस्तोत्रम् इति एकं स्तोत्रं यन्मया लिखितमासीत् तत् पठामि। अत्र विविधानि छन्दांसि वर्तन्ते। प्रथमं तु अस्ति प्रमाणिका छन्दः, तदधुना पठामि। पाण्डवस्तोत्रम्। युधिष्ठिरं वृकोदरं धनञ्जयं यमद्वयं नमामि पञ्चबान्धवान् परस्परानुरागिणः कलत्रिणस्तु कृष्णयैकदारिणो जितेन्द्रियाः महारथाः पृथासुता हरिप्रियाश्रियायुताः महाधनुर्धरा नरा महाबला जरामराः अवन्तु मामहर्निशन्तु हस्तिसाह्वयेश्वराः भजे हि तान् महामतीन् सदैव पार्षतीपतीन् ददाति केवलोऽपि यत् स्मरस्तुखं धनं महत्। अत्र स्मरः नाम स्मरणं। नमामि धर्मचारिणं गभीरमुत्तमं नृणां कठोरधर्मपालकं क्षितीश्वरं युधिष्ठिरं महाबलं दृढव्रतं नमामि वायुसम्भवं द्वितीयपाण्डुपुत्रं
सदैव भीममुत्तमम् भजेऽर्जुनं महाशरं नरं नरोत्तमं परं स्वशत्रुतापदायिनं स्वबन्धुमोदवर्धनम् न यत्तमः कुलेऽस्ति कोऽपि सुन्दरस्वरूपवान् नमामि मद्रजासुतं तमीप्सितं चतुर्थकम् भजेऽनुजं कनिष्ठकं गुणैर्गरिष्ठमुत्तमम् शुभं हिमाद्रिकासुतं सहेश्वरं महागुणम् सदैव धर्मवायुवृत्रहाश्विनी कुमारजाः अवन्तु मां हि पाण्डवावरूथिनी सुयुक्तपाः धृष्टद्युम्न सहोदरी सुपतयः श्रीकृष्णभक्ताः शुभा येषां धर्मसुतोऽग्रजोऽनिलसुतो ह्यन्योऽर्जुनो मध्यमः माद्रीजौ नकुलस्तथैव सहदेवश्चानुजौ सुन्दरौ ते श्रेष्ठा बलशालिनो युधि महात्मानः सदा पान्तु माम् पञ्चाननकृपापात्रम् पाञ्चाली भर्तृपञ्चकम् पञ्चबाणवशात् दूरम् पञ्चकृत्वो नमाम्यहम् यैरादर्शमुदर्शितं तदुचितं पुण्यं शुभं जीवनं तद्धर्माचरणं कृतं भगवतः कृष्णस्य भक्तिः कृता श्रीकृष्णाननपङ्कजात् प्रकटिता गीता यदर्थं शुभा लोकान् पाठयितुं भुवां प्रकटिता मां पान्तु ते पाण्डवाः बाल्यादेव निपीडिता जतुगृहे दाहाय च प्रेषिता राज्यान्निष्क्रमिता वनं हि कपटद्यूतेन सम्मोहिताः पाञ्चाली पटकर्षणेन कुपिताः सन्त्रासिताः कौरवैः सन्मार्गं खलु पाण्डवा न मुमुचुर्येतत्सतां लक्षणम् दिव्यं तत्परमं शुभं सुचरितं पाण्डोस्तुतानां महत् ग्रन्थे संकलितं महाद्भुततमं तत् श्रीमहाभारते श्रेष्ठं पञ्चमवेद इत्यभिहितं पाठ्यं जनैः सन्ततं कल्याणं कुरुतां प्रियं मम सदा पार्थान् नमामीश्वरान् एवम् अत्र पाण्डवस्तोत्रं समाप्तम् अधुना एकमहं मम काव्यं नाम एकं श्लोकं श्रावयितुम् इच्छामि मया नवीनः कश्चन नवीनं वृत्तं मया लिखितमस्ति तस्य वृत्तस्य नाम अस्ति मधुरा इति तस्मिन् एकं श्लोकमहं पठामि अस्य लक्षणमपि मया कृतमस्ति सरसरलग इति लक्षणमस्ति षड्भिस्तरौ सरौ मधुरेयं लघुर्गुरुः इति लक्षणं कृत्वा मया एतत् वृत्तं निर्मितम् अधुना स्वागतं स्वागतम् इदानीं श्लोकद्वयम् अस्य पठामि एतत् स्तोत्रमस्ति प्रेमदशकम् इति तस्मात् श्लोकद्वयं पठामि श्यामे त्वदक्षिजा करुणार्द्रा दृगायता नष्टप्रभं हरेर्विरहेण व्रजं पुनः सञ्जीवयत्यहो गरिमा तेरतेरयं संसारखेदिते मयि लेशं निपातयेः इत्येवं लघुगुरु इति किञ्चित् क्रमेण पुनश्च लघुगुरु इत्येवं क्रमेण एतद् वृत्तं गच्छति त्वत्प्रेम संस्तुवे कियदानन्दमन्दिरे यद्वीक्ष्य देवता अपि मुग्धा ववन्दिरे यन्मादकं सतां मधुरं लोकनन्दिरे राधात्मजार्चति स्तुतिभिस्तद्व्रजेन्दिरे इति एतत् वृत्तमत्र कवीनां पुरतः उद्घाट्य अहम् अधुना विरमामि सर्वेभ्यः नमः तथा च आचार्यवर्येभ्यः पुनश्च प्रणामाः धन्यवादः धन्यवादाः मम ध्वनिः श्रूयते वत्सजी जी श्रूयते अस्तु इदानीमहं डॉक्टर सुधा महाभागामि
सुधिभिज्ये सुधोपास्य प्राज्यया लोकरञ्जिता सुधाराभिवर्षिणी। डॉक्टर सुधा अत्र विनीतं मया यदि यत् समग्रस्य काव्यं कुर्यादि निवेदयामि महोदय। ओ सुधा जी आपकी आवाज नहीं आ रही है। सुधा दया कृपा स्वयंत्रम् अन्म्यूट् इति कृत्वा भवती अत्र प्रस्तौति। हरिओम। सुधा जी आपकी आवाज नहीं आ रही। न श्रूयते महो। अनम्यूट करिए। आपकी आवाज नहीं आ रही है। अरे यार अस्तु तावत् जी इदानीं श्रूयते। यावत् समाधानं भवति तावदहं श्रूयते। ओम ओम। सुधा सुधा महोदय। हरि ओम डॉक्टर सुधा महोदय। न श्रूयते। वत्सजी अग्रिमम् अस्माकं कविमहोदयम् आह्वयामः। यावत् तत्र समाधानं भवति तावदहं हिमांशु महोदयं निवेदयामि। अत्र अस्माकं मध्ये समुपस्थिताः सुकवयः हिमांशु महाभागाः। बत्सराज जी महोदय, बत्सराज जी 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 एकं निवेदयितुमिच्छामि। इदानीं 20 मिनिटानन्तरं पुनः आगच्छाम्यहम्। अस्तु अस्तु अस्तु। एवं वत्सभ्राता हिमांशु महोदयम् आह्वयामः। जी जी भवतु। ओम नक्ते सभ्यायते चेन्दुः करैः पीयूषवर्षणम् समाह्लादकर श्रीमान् हिमांशुर्ह्वयते मया। अत्र निवेदयामि डॉक्टर हिमांशु महाभागा। सर्वप्रथमम् अस्मदीयान् गुरुश्रेष्ठान् श्रीमद् शुक्लगुरून् नमामि। तान् आश्रित्य एव मया पूर्वम् एकं पत्रं लिखितमासीत् तेभ्यः। अद्य तदेव श्रावयितुमिहे। काव्यकान्तं नुमः सत्सुभान्तं नुमो भारती भाविधान प्रधानं नुमः। राजधानी निवासं प्रमोदं सतां श्रीरमाकांत शुक्लम नुमः श्रद्धया। उस समय मैं गाजियाबाद में था तो तब की बात बता रहा हूँ। यो हिमांशुश्च गौतोऽधुना वर्तते गाजियाबाद देशे वसेत् सोत्र वै पत्र लेखैः स्वमोदं समामन्यते काव्यपंथानुमाश्रित्य संजीवती। और गुरुजी ने जो काव्य लिखा है उसके विषय में, भाति में भारतम चेति भक्ति श्रुतम देश भावैर्भृतम गौरवावर्धकम सुप्रसिद्धम सुकाव्यम भवद्भिः कृतम नैकवारं श्रुतं तन्मया त्वन्मुखात्। शोध काले यदाहं मुदा चावसं राष्ट्रीय संस्कृते विप्र संस्थानके तत्र भोपाल देशे मुहुः काव्यकृत हे काव्यकृत मुहुः काव्य सम्मेलने दृष्ट्वा स्वामहो भाति में भारतम भाति ते भारतम चेति काव्यद्वयं दृष्टवांश्चाप्यहम्। भातिनो भारतं चेति वै लेखने वर्तते मधुरुचिर्भाव विख्यापिनी। देववाण्या च ये जीवमाना जनाः तेषु चादर्श रूपो भवान् मन्यते त्वां समाश्रित्य
शोधाच जाता पुनः काव्ययूनां कृते प्रेरणादायकः। और उसके बाद में गुरुजी ने क्या किया है उसका वर्णन है। संस्थापिता ही भवता परिषच्य दिल्यां काव्य प्रकाशन करी देववाण्याः स्यात्स्था कवि प्रभृति लोक शिव प्रदेति सत्कामनाभिः धन्य वचो ब्रवीमि। और अन्यच्च गुरूणाम् अन्यत् काव्यमपि अस्ति यद् मया भोपाल परिसरे श्रुतम्। सर्वे वदन्ति बाबा वार्धक नमो नमस्ते इत्येतदस्ति काव्यं भवतां मुखात् श्रुतं यद् व्याख्यानकारी शैली मध्ये प्रयुज्यते या हर्षन्ति केन तस्याः विद्वन्नमो नमस्ते। एवञ्च अनुष्टुबद्धान् कांश्चित् अन्यान् द्वित्रान् मेट्रोयानं समाश्रित्य कविता भवदास्यतः श्रुता मोदं भृता नूनं भोपाले कविमेलने विद्वन् नरवरे चाहं नौरा नगरस्थले श्रीमद्बाबा गुरोरास्यात् शब्दशास्त्रमधीतवान् मध्ये मध्ये च काव्यानि माघादीन्यपि दृष्टवान् तस्माद् रुचिर्मदीयापि जाता शब्दनिगुम्फने। न कदापि नरो कुर्यात् काव्यं यत्नशतैरपि स्वाभाविकी तुल्याधारा कैश्चिन्नैव निरुध्यते। भावत्कं हि वपुर्यश्च शुक्लवस्त्र सुवेष्टितं सरस्वती प्रसादस्याल्लक्ष्यते भवतां कलितानव्या कास्ति मां सूचय। श्रवाणी रामं प्रदामी पोस्ट होती है उन पर मैं कमेंट के रूप में श्लोक करता हूँ, लेकिन अभी फिलहाल काल की अल्पता के कारण मैं इसे ही सुना के गुरु जी की सेवा में प्रणाम निवेदित करता हूँ। धन्यवादाः डॉक्टर हिमांशु महाभागाः। इदानीमहम् अत्र अस्माकं कविषु अरविन्द महोदयाः अपि सुधा महोदया तेषां ध्वनिः इदानीं श्रुतिगोचरं भवति वा? हरि ओम्। सुधा महोदये समाधानं भवति? वत्स जी जी सुधा महोदय अत्र विराजते वा? जी तावदग्रिमम् आह्वयामः कविवर्यम्। अस्तु तर्हि अरविन्द महोदय तेषां कृते मया अत्र पद्यकुसुममिदं प्रस्तूयते। जी अरविंद जी कुछ देर के लिए बाहर गए हैं। अग्रिम। अत्र खलु अग्रे श्रीमन्तः युवरारायि महोदयः। कविस्तु युवराजोऽयं भट्टरायि कालजि भवन्तः कृपया अन्मुचिरित्वा स्वकाव्यं प्रस्तुवन्तीति अवसरः। जी युवराज महाभागा अत्र एव। जी अरविंद जी आ गए, उनका करिए। अस्तु अस्तु अरविन्द महोदयाः अरविन्द महाभागाः अहं निवेदयामि कृपया यन्त्रम् अन्म्यूट् कुर्वन्तु। आमाम्। एकेन पद्येन एतेषां स्वागतम्। ॐ अरविन्द महाभागाः दिव्य कमललोचना कथं गमे भगवन् भवताम् अभिनन्दनम्। ओम भवताम् अभिनन्दनम्। अभिनन्दनपुरस्सरम् अहं निवेदयामि चित्तः अरविन्द महाभागा। सादरं नमो नमः। अद्य परम पूज्यानां गुरुवर्याणां जन्मदिनं वर्तते। भवन्तः दीर्घायुष्यं लभन्तामिति अस्माकं प्रार्थना वर्तते। एकं पद्यं मात्रे भगवत्यै आदौ समर्पयामि, तदनन्तरं पञ्चपद्यानि
गुरुवर्येभ्यः समर्पयिष्यामि। कोविद वृंद शतार्चन पूजिल, कोविद वृंद शतार्चन पूजिल, काव्य नदीष्णमहं बहु वन्दे। भारती ते कृपयानुदिनं मम भाव सरिद् वहते मृदु गुंजे। नैव धनं न बलं न च भूमि, महो न कलत्र कराम्बुज चुम्बम्। कामय एव तु पादरजः, कामय एव तु पादरजः, कविमान विवर्धिनि काव्य निकुंजम्। कामय एव तु पादरजः, कविमान विवर्धिनि काव्य निकुंजम्। इदानीं गुरुवर्येभ्यः सद्य एव विरचितानि पंचपद्यानि समर्प्यन्ते। अत्र गुरुवर्याणां नाम कीर्तितमस्ति, यतोहि उच्चारणं भविष्यति तर्हि क्षन्तव्योऽस्मि। दीपकं हस्तयोस्त्वं ज्वलन्तं सखे, दीपकं हस्तयोस्त्वं ज्वलन्तं सखे, देश देशान्तरं गच्छ नीत्वा कवे। देशभक्तः कवित्वानुरक्तः कविः, श्रीरमाकान्त शुक्लः स एकोऽधुना, श्रीरमाकान्त शुक्लः स एकोऽधुना। क्षम्यतां नामग्रहणेन। स्रग्विणी कामिनीयं, स्रग्विणी कामिनीयं वृणोति प्रियं, यं कवीन्द्रं प्रसन्नाननं मानदम्। भाति में भारतमिति बहुकीर्तितं विश्रुतं महाकाव्यं। स्रग्विणी कामिनीयं विरळोति प्रियं, यं कवीन्द्रं प्रसन्नाननं मानदम्। तं भजामो वयं सर्वदा सादरं, श्रीरमाकान्त शुक्लं कवीशं बुधम्, श्रीरमाकान्त शुक्लं कवीशं बुधम्। तृतीयं पद्यं। सन्ति केचिन्महाकाव्यकाराः श्रुताः, सन्ति केचिन्महाकाव्यकाराः श्रुताः, सन्ति केचित् कथागाररूपाः शुभाः, सन्ति केचित् कथागाररूपाः शुभाः। किन्तु शुक्लस्य सौक्ल्यं, किन्तु शुक्लस्य सौक्ल्यं विशिष्टं मतं, यत्र सर्वे कवीशा विलीना ध्रुवम्, यत्र सर्वे कवीशा विलीना ध्रुवम्। गुरुवर्याणां घोषः अद्भुतः। काव्यपाठ काले दिव्य घोषः अद्भुतः प्रतीयते। तमनुसृत्य पद्यमेकम्। यस्य गंभीर काव्यस्य घोषोद्भुतो, यस्य गंभीर काव्यस्य घोषोद्भुतो, येन खेलीयते मेघराजोचिरम्। मेघः भयात् लीयते क्वचित्। येन सद्यो विलीनो हरिर्लक्ष्यते, हरिर्सिंहः, येन सद्यो विलीनो हरिर्लीयते हरिर्लक्ष्यते, कानने कानने सैष शुक्लो द्वयः। पुनः इदं पद्यम्। यस्य गंभीर काव्यस्य घोषोद्भुतो, येन खेलीयते मेघराजोचिरम्। पुष्करावर्तकादयः। येन सद्यो विलीनो हरिर्लक्ष्यते, कानने कानने सैष शुक्लो द्वयः। कविसिंहाः विलीना भवन्ति इति भावः। अन्तिमं पद्यं। जीवतात् सर्वदा श्रीगुरूणां गुरुः, जीवतात् सर्वदा श्रीगुरूणां गुरुः, काव्यकुञ्जं सदा हर्षयन् मोहयन्। आयुषां प्राप्य वन्द्यः सहस्रं भुवि, स्वस्थदेहो रमाकान्त शुक्लो गुरुः, स्वस्थदेहो रमाकान्त शुक्लो गुरुः। एतावदेव समर्प्य
विरमामि। नमो नमः। धन्यवादाः महाभागाः। अत्यन्तं सुन्दरवचनैः महाभागाः अत्र गुरूणाम् अभिवन्दनं कृतवन्तः। महाभागाः अत्यन्तम् अर्घ्यामि। इदानीं श्रीमन्तः युवराज भट्टराई महाभागाः कवित्तो युवराजभुजं भट्टराई इति नामकः कालजित् काव्यकर्तारं काव्यपाठ्यमन्त्रैः युवराज भट्टराई महाभागं कृपया महाभागाः भवन्तो अत्र समागत्य स्वकाव्यं प्रस्तुवन्तु इति युवराज भट्टराई। युवराज जी उपस्थित नहीं है। अग्रिम कवि। अरे भैया सुधा जी आ गई हैं। जी जी सुधा जी का कर लीजिए। सुधा महाभागा। श्रूयते वा अधुना? सुधा भगिनी मम शब्दः श्रूयते वा? इदानीं श्रूयते। इदानीं श्रूयते। श्रूयते वा? अस्तु। नमः सभायै प्रप्रथमं रमाकान्तशुक्लवर्येभ्यः मम प्रणामाः। तेषां जन्मदिने मया रमां रमाकान्तं च उद्दिश्य तेषां कृते आयुरारोग्यसौख्यं दातुं प्रार्थनापूर्वकं श्लोकं अत्र पठामि। प्रथमं यज्जन्मना भूमिरिहास्ति धन्या यद्वाचि धन्या रमते च वाणी रम्या रमाकान्तयुताशिषा च अत्रार्यं रमाकान्तम् अवत्वमोघम्। प्रणामाः। अस्मिन् कविसमवाये अहमपि दत्तावकाशः इति अतीव धन्यां भावयामि। तदर्थं वैदिकगणस्य सर्वेषामपि अङ्गानां मम धन्यवादाः समर्प्यन्ते। अत्र रमन्ते कुत्र देवताः इति मया रचितं किञ्चित् पद्यम् अत्र श्रावयामि। अस्य पद्यस्य पृष्ठभूमिका एवम् अस्ति। निर्भया केस् इति यदभवत् डेल्ली मध्ये वर्षेभ्यः पूर्वं, तदवसरे मया अत्र भारतभूमौ यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः इति वेदवाक्यं यदस्ति तत्र एव अत्र एवम् अनार्यकार्यम् अभवत् इति मनसि यत् दुःखम् अजायत, तदनुसारं यत्किञ्चित् अत्र लिखितं तद् अहं पठामि। रमन्ते कुत्र देवताः इति पद्यस्य नाम शीर्षकम्। शुश्रूषस्व कदापि मा वदपतिं प्रत्युत्तरं तद्गृहे स्वश्रूं चादरपूर्वमेव कलय प्रीण्यात्तिसौ नाचिरात् एवं त्वं कुरु मैवम् इत्थम् इति यद्योषिज्जनाः सर्वदा सर्वैरप्यनुशासिता हि पुरुषो नैकेन वादिष्यते। स्वमम्बां पितरं स्वबन्धुनिवहं भ्रातॄंस्तदीयाः सखीः स्वग्रामं स्वगृहं किमत्र बहुना स्वं नामधेयं च या सन्त्यज्यात्र गृहं तवागतवती सर्वात्मना तां प्रियां प्रीत्या त्वद्गृहिणीं भजेति पुरुषं को वानुशास्तेव नौ। दुःखं या सहते विना निजकृतं दोषं च या दण्ड्यते सन्दर्भोजितमात्मसंयमपरा न द्वेष्टि दोषान् परान् चेटी सूपकरी ह्यशुल्कसचिवा सा पृच्छते अध्यापिका भर्त्रा किं तव कार्यमत्र भवने प्रस्थाप्य बालांश्च माम्। यद्देशापि करोति कर्म हि समं कार्यालये अर्थक्षमं हृद्यं तद्धनमेव भाति न भवेत् गार्ह्यं तु कार्यं मितम् आद्यं त्वद्गृहकार्यमेव परमं पश्चात् तु कार्यालयम् इत्येवं परिह्यते अत्र वनिता स्वैर्बन्धुभिः सन्ततम्। भूमौ मानवजीवने अर्धम् इयमेवेतीति सन्दर्शयन् स्तोमां शङ्कर आवहन् निजतनौ अर्धाङ्गिनीं प्रेयसीम्।
कर्मक्षेत्रमथार्थिकं च वनिताध्यास्तेऽधुनार्धाङ्गिनी धर्मं स्यात् भरतान्वयैरवमता सा श्रेष्ठदेशेऽत्र किम् कन्या श्रीरिति संस्कृतिर्वदति यत् तस्यादरात् भारते कन्यां ये कनकप्रदानविधिना स्विचक्रुराधृत्यताम् मान्यास्त्रे स्तुतिवाक्यबोधितधियः प्रापय्य पत्युर्गृहं साम्राज्ञीत्यवदत् ऋजोक्तवत् वचसा न पैतृकं तद्विधम् अस्यां कन्यकया सहैव कनकं चान्विष्यते यैः परं पीड्यन्ते पितरस्तथा युवतयः क्रूरैश्चिरं बन्धुभिः वेषाभूषणभाषणादिषु च ये मे भारतं श्रेष्ठमित्याक्रोशन्ति किं चरन्ति भरतेन आदिष्टमार्गे क्वचित् अस्यां नावमता बभूव भुवि काप्याश्चर्यमेतत्पुरा यस्मात् मातृवदाचरत् सुमतयो नारीषु सत्पुरुषाः ईदृग्भूमिरियं किमत्र समभूत् किं श्रूयते प्रत्यहं निर्भाग्या वनिता भियैव विचरत्याहूयते निर्भयाः इत्थं कर्मपथेषु वीथिषु च तदा विद्यालयेषु स्त्रियः कृत्यां सम्मुखम् असख्य बहुलान् सभ्येतरान् यान्ति यत् विद्यायाश्च सरस्वतीति पदसङ्कल्पोऽत्र भाति स्त्रियां विद्यावद्भिरनार्यकर्मभिरहो अत्रैव स्त्रियः पीडिताः पूज्या न्यार्य इति श्रुतेर्गिरमतः स्मृत्वा मनः खिद्यते हास्यं वा तदिह प्रकाममथवा बाष्पास्पदं नेत्रयोः भार्या वा तनया स्वसापि स च सखी मातेति वा तत्पदं श्लाघ्येऽस्मिन् भरताङ्गणे भवतु समानिता भारतैः अत्यन्तं निजवेतनेन नितरां दृप्ताश्च नार्यः क्वचित् वृत्त्यर्थं हि कुटुम्बपोषणपराः क्लेशं सहन्ते पराः साख्यार्थं सुकुटुम्बभारभरणे कुर्व प्रयत्नाख्यमि ता व्यर्थं तुलनां प्रयान्ति धन्यी दर्पान्विताभिश्चिरम् स्वातन्त्र्यं तु वरं परन्तु विनयस्त्रीणां सदोत्कर्षकः ज्ञातव्यं स्फुटमेव कार्यमथ च कार्यं च ताभिः स्वयं कर्तव्येषु तथा विचक्षणतया सां चात्मसम्मानने वर्तेरन् गुरवः सदा यदि सहैवाभिर्हि नीतिर्भवेत् या नारी वपुषो नरादिह बले न्यूना तु नूनं भवेत् सा शक्ता मनसा दृढेति निरामि अस्मिंश्च शङ्का हि का शक्त्या सा क्रियया कुटुम्बभरणं बुद्ध्या तथेच्छाबलात् धत्ते वात्र रमेत सावगणिता चेत् देवता काभिभोः सा अत्र अवगणिता चेत् न बहुमानिता चेत् कापि देवता अत्र रमेत वा इति मम प्रश्नः अस्मिन् पद्ये रमन्ते कुत्र देवताः इति धन्यवादाः पुनरेकवारं गुरुवर्येभ्यः प्रणामाः नमस्ते धन्यवादाः भगिनी। इदानीम् अहं सर्वराजभट्टराय महोदयः तं निवेदयामि, कृपया महाभागाः अन्म्यूट् कृत्वा भवन्तः स्वपद्यान् स्वकाव्यमत्र प्रस्तुवन्तु इति विनिवेदयाम्यहम्। ओम्। श्री युवराज भट्टराय महोदयः। महोदय इदानीमपि न दृश्यते ऋषिराज पाठक महोदयम्। अस्तु, अग्रे अस्माकम् अनुजः अजयः। अजयस्तु जये सिद्धः श्लोकनिर्माणपुङ्गवः काव्याभ्यासे सदा लग्नः प्रकृत्या लोकविश्रुतः। अजयं निवेदयामि, कृपया अजयः अत्र आगत्य स्व अष्टकं प्रस्तौतु। ओम आरंभे तो श्री गुरुचरणौ मम प्रणामः। अत्र ज्येष्ठाः श्रेष्ठाः धीमन्ताः उपस्थिताः तानपि सर्वान् नमस्कृत्य स्वकाव्यं प्रस्तौमि। मयापि एकम् अष्टकं लिखितमस्ति। तर्हि भारताष्टकं कीदृशं मे भारतम् आसीत् कीदृशं भवेत् इत्यस्मिन् विषये कानिचन पद्यानि गुरुकृपया लिखितानि सन्ति, तान् अहं समर्पयामि। प्रभायस्य भूमण्डले भाति नित्यं मजस्रञ्च भूमौ हि वेदाश्च भान्ति
तथा भारतं मे प्रियङ्काशते भो न चान्यन्न जाने न जाने न जाने तुषारं किरीटो मतिर्यस्य गीता समुद्रो निशम्वये मरिमृज्यतेऽपि तथा संस्कृतं भारती भारतस्य न चान्यन्न जाने न जाने न जाने शुचिर्भयते यत्र गंगा प्रवाह सदा पावमानी हि धर्मेच्छुकानां गतिश्चात्र बन्धो विभाति प्रकृष्टा न चान्यन्न जाने न जाने न जाने वसन्ते वसन्तं गृहस्थं विलोक्य द्युलोके दिवौकाहि निर्भर्त्सयन्ति यथा भारते भारतं च स्वभाग्यं न चान्यन्न जाने न जाने न जाने गुरूणां कुटुम्भो जवद्येव शिष्या गुरुर्यत्र सान्दीपनि देशमध्ये सुदामा समो भारते नास्ति मित्रं न चान्यन्न जाने न जाने न जाने हरिद्वार काशी पुरी कञ्चयोध्या नगर्यो विशालाश्च संरक्षिका वै सदा भूतिमत्यो मतिं प्रेरयन्त्यो न चान्यन्न जाने न जाने न जाने मुनीनां तपश्चा श्रमेषु शुभ्रशोभं समुच्चारणं वेद मन्त्रस्य नित्यं मरुद्वाहवाहं मनः पावयन्तं न चान्यन्न जाने न जाने न जाने महेन्द्रश्च विन्ध्यो गिरीणां प्रभास गुहायां हि देवाः सदा मुक्तिलग्ना अहं भारतं तादृशं चैव जाने न चान्यन्न जाने न जाने न जाने न चान्यन्न जाने न जाने न जाने पुनः गुरुचरणौ नमस्कृत्य स्ववचांसि विरमामि। ओम्। ओम धन्यवादः अनुजः महोदयः अत्र प्रस्तुतवान्। इदानीमहम् अग्रे एकः अस्माकं सुकविः भ्राता ब्रजेशः। तर्हि ब्रजेशम् एकेन पद्येन। ब्रजेशं चेतसा दिव्यं भव्यकाव्यविचक्षणं काव्यपाठरतं भव्यं काव्येऽस्मिन् विनिवेदये। अस्मिन् कविसमवाये अहं निवेदयामि ब्रजेशभ्रातरम्। तर्हि ब्रजेशमहोदयः। ध्वनिः श्रूयते वा? जी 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 भरतः श्रूयते। साहित्यविशेषवैदिन्यै काव्यपरिषदि मम अतिथतयः अद्य आदौ येषां जन्मदिनावसरे इयं काव्यसङ्गोष्ठी समायोजिता तेषाम् आचार्याणां चरणकमलौ एकं पद्यपुष्पं समर्पयामि। शारदा सारकासारे गाहितं जीवनं बुधै तेषां जिनिदिनं श्रेयस्करं भूयात् विभावये। तदनु मम काव्यपुञ्जं भवतां सर्वेषां प्रियं स्यात्
इति विभावयितुम् एकं पद्यं प्रस्तौमि। मदीयरसमाधुरी विलसतान्मुदा भूतले सुबोधवनिता नवा कुसुमिता रसाप्लाविता मनोरमयतान्मुहुर्मुहुरियं यति प्राञ्जला विधाम विदुषां कुमारवयसां चिरङ्कामये। तदनन्तरं सर्वेपि जानन्ति यदा मम प्रियः विषयः शृङ्गारः अस्ति, यतोपि कालिदासस्य अधिकः प्रभावः मयि दृश्यते, यतः मम शृङ्गाररसे तत्रापि विप्रलम्बशृङ्गारलिखितानि कानिचन पद्यानि सन्ति, तेषां पठनम् अहं करोमि। तत्र आदौ कस्यचित् प्रेमिणः मनसि वा स्वप्ने एका कन्या दृश्यते, तर्हि सा का इति विचारयितुम् एकं पद्यमस्ति। उपेत्य शयने वतं सयति देवनं मामकम् उपेत्य शयने वतं सयति देवनं मामकम् पुरीस्थसरसि प्रभावयति कञ्जराशिं मुदा पुरीस्थसरसि प्रभावयति कञ्जराशिं मुदा विलोक्य नयने रमान् जगति लब्धनिर्वाणके मनोहरति या विधेरसतु सास्तिका सत्वरम्। मम यद् एवमेवं सर्वं करोति सा का अस्ति इति सत्वरं वदतु। इतोपि एकं श्लेष अलङ्कारम् अधिकृत्य एकं पद्यं लिखितमस्ति। द्वितीया सा मे प्रथमा सापि मामिका द्वितीयाया विना कर्म नास्ति प्रथमया त्वहम् इति नाम द्वितीया अद्वितीया सा द्वितीया नाम एका पत्नी अस्ति सा, तर्हि सा पत्नी अद्वितीया मम, अपि च सा एव प्रथमा अपि मामिका आसीत्, नाम सा आदौ प्रेयसी आसीत्, इदानीं सा द्वितीया जाता, पत्नी जाता। पुनश्च द्वितीयाया विना कर्म नाम द्वितीयाया विना कर्म न सम्भवति, यथा कारकप्रकरणे वयं पश्यामः तथैव अत्र तस्याः विना मम कार्यं न चलति। पुनः नास्ति प्रथमया त्वहम्, अपि च सा प्रथमाया आसीत् मम प्रेमिका, तया विना मम अस्तित्वं नास्ति इति कथनस्य अत्र तात्पर्यं। पुनः इदानीं लाक्डौन् पिधानमिति बहुवारं श्रूयते, अस्माभिः अनुभूतमपि, तर्हि तस्मिन् काले कीदृशी अस्माकं परिस्थितिः प्रेमिणाम् इति वक्तुम् एकं पद्यं प्रस्तौमि। सञ्चष्टे मम मानसं सुदिवसान् सम्मेलितुं प्रेयसीम् सञ्चष्टे मम मानसं सुदिवसान् सम्मेलितुं प्रेयसीम् न्यूनायन्त इमे तदा पुनरिदं बन्धं परिवृध्यते गत्वोल्लासमुखं मदीय हृदयं प्रत्येति दुःखार्णवम् कस्मान्नौ प्रणये सुरो भवतिः भूयास्सुरो हे विदे। नाम कस्मान् असुरः भवति, सुरः भूयात्, सुष्ठुराति इति सुरः, तर्हि सुरः भूयात् इति भावः। तदनन्तरम् अस्माकम् एकं ध्रुवपङ्क्ति अस्ति, किं जीवनं त्वां विना इति अधिकृत्य पञ्चकं विलिखितं। नाम यदा पत्नी गच्छति तर्हि अस्माकं परिस्थितिः कीदृशी भवति, अस्माकं प्रेयसी यदि दूरं गच्छति चेत् कीदृशी परिस्थितिः इति प्रस्तोतुम् इति भावनां प्रदर्शयितुम् एकं पञ्चकं प्रस्तूय विरमामि। याता त्वं निलयाद्यता स्वनिलयं चेतस्ततो रोदिति याता त्वं निलयाद्यता स्वनिलयं चेतस्ततो रोदिति विद्रोहं कुरुते मदीय हृदयं स्पन्दे विनाहं तया विद्रोहं कुरुते मदीय हृदयं स्पन्दे विनाहं तया किञ्चिन्नैव विलोकनाय यसतो रुष्टे मुदा लोचने सर्वं शून्यतमं विभाति वनिते किं जीवनं त्वां विना मन्तूयामि यदा मदीय रसना गद्गद्यति त्वत्कृते स्वान्तं मे नितरामिषुध्यति पुनश्चात्माथ तन्तस्यति स्वप्ने वोषसि मा कुशुभ्यति मुदा दोषोऽस्ति ते स्वीकुरु
विश्वं मे तव पक्षगामि विदितं किं जीवनं त्वां विना। यदा अहं क्रुद्धामि तदा मम जिह्वा स्खलति, पुनश्च मम सर्वाण्यपि अङ्गानि मम विरुद्धं कार्यं कुर्वन्ति चेत् सर्वमपि मम विरुद्धमस्ति चेत् कथं त्वां विना कथं जीवामि इति तात्पर्यं। पुनश्च यानात् पुष्करवंशजैस्थगयिता वृष्टिर्मनोह्लादिनी, तव यानात् पुष्करवंशजैः स्थगयिता वृष्टिः मनोह्लादिनी। गानं चोपवने हि कोकिलकुलैर्मन्ये यथा विस्मृतम्, नृत्यन्नैव चरन्ति लास्यकुशला वाताः प्रवान्त्युष्णका। विश्वं मे विपरीतमेव वनिते किं जीवनं त्वां विना। लूताजालयुतं रजो विलसितं गर्ह्यं गृहं भासते। इदानीं तस्याः गमनात् परं गृहस्य कीदृशी परिस्थितिः इति प्रदर्शयामि। लूताजालयुतं रजो विलसितं गर्ह्यं गृहं भासते। पक्वं नोज्ज्वलितं कुभोज्यमनिशं कंस्तेह जिह्वातलं। वासोरासीदितस्ततः प्रसरितो यातात् परं सद्मनो। भृत्याये निलयाधिपात् प्रियतमे किं जीवनं त्वां विना। इदानीमहं भृत्याय निलयाधिपात्, यतोहि तव गमनात् परं तर्हि किं जीवनं त्वां विना इति। अन्ते एकं पद्यं। धर्म्याणि स्थगितानि सद्मवदने स्तुब्धा च रङ्गावली। धर्म्याणि स्थगितानि सद्मवदने स्तुब्धा च रङ्गावली। यज्ञादीनि भवन्ति नो प्रतिदिनं वृन्दारकाराधना। विश्वस्मिन्नपि लोचने मृगयतो वित्सवोत्सवे त्वां प्रिये। गेहत्वं हि विनष्टमेव गमनात् किं जीवनं त्वां विना। किं जीवनं त्वां विना इत्युक्त्वा वाचः विरमामि। नमांसि। ओ धन्याः महाभागाः पण्डितो प्रदेशः। इदानीम् अस्माकं सुकवयः दयारामगौतमवर्याः श्रीरामो विद्यायास्तु दयादाक्षिण्यपुरकः अनुजोऽयं समायातः श्रीदयारामगौतमः। श्रीदयारामगौतमः अत्र निवेद्यते। कृपया भवन्तः अत्र आगत्य स्वकाव्यं प्रस्तुवन्तु इति। प्रणामः। दयारामगौतमः। धन्योऽस्मि। प्रणामः समेभ्यः। गुरुवर्येभ्यः शुभकामना पुरस्सरं नतिततिः वितीर्य काव्ये पाठम् आरभे। आदौ मङ्गलात्मकम् एकं पद्यं। श्रद्धरा छन्दसि। विद्यां बुद्धिं विवेकं प्रथयतु सततं त्वायुरारोग्यकीर्तिः। विद्या बुद्धिं विवेकं प्रथयतु सततं त्वायुरारोग्यकीर्तिः। प्रेम स्नेहार्द्रभावान् विविध विषयकं शास्त्रतत्त्वं समन्तात्। प्रेम स्नेहार्द्रभावान् विविध विषयकं शास्त्रतत्त्वं समन्तात्। नित्यं वा वन्द्यमानं भवतु चरणकं जीवितं दीनहीनं। नित्यं वा वन्द्यमानं भवतु चरणकं जीवितं दीनहीनं। शुक्ला सा शारदाम्बा भवतु भुवनके श्रद्धरा संवृता नः। शुक्ला सा शारदाम्बा भवतु भुवनके श्रद्धरा संवृता नः। अपरं गुरुवर्याय समर्प्यते द्वे पद्ये। शुक्लः शुक्लाम्बरायाः सदृश इह सदा राजते भारते विद्। शुक्लः शुक्लाम्बरायाः सदृश इह सदा राजते भारते विद्। पद्मश्रीर्यस्य शोभां विकिरति भुवने स्रग्विणी नायकोऽसौ। पद्मश्रीर्यस्य शोभां विकिरति भुवने स्रग्विणी नायकोऽसौ। देवाः सप्तर्षयस्ते दिशि विदिशि चरन्तो वरेण्या महान्तो। देवाः सप्तर्षयस्ते
दिशि विदिशि चरन्तो वरेण्या महान्तो दीर्घायुष्यं प्रदाय प्रददतु भवते भीप्सया भीप्सितानि दीर्घायुष्यं प्रदाय प्रददतु भवते भीप्सया भीप्सितानि अपरम् लोके द्वे सततिं विहन्ति विदुषामानं च रक्षत्यहो लोके द्वे सततिं विहन्ति विदुषामानं च रक्षत्यहो दारिद्र्यं त्वपनेतुमत्र कुरुते यत्नाननेकान् सदा दारिद्र्यं त्वपनेतुमत्र कुरुते यत्नाननेकान् सदा राष्ट्रं पुत्रसमं विचिन्त्य सततं पुष्टीकृतं तं नरम् राष्ट्रं पुत्रसमं विचिन्त्य सततं पुष्टीकृतं तं नरम् रामो रक्षतु शत्रुसङ्घकुजनेभ्यः सन्ततं कामये रामो रक्षतु शत्रुसङ्घकुजनेभ्यः सन्ततं कामये अधुना त्रिपद्यात्मकं वर्तते अर्थोऽस्ति मूले सखे इति अर्थस्य प्रभावः लोके अधुना दृश्यते एव सर्वैः अतः तमाधारीकृत्य यत्किमपि लिखितम् विद्वांसं ग्रसतीह मूर्खमथवा बन्धूंस्तथा सज्जनान् विद्वांसं ग्रसतीह मूर्खमथवा बन्धूंस्तथा सज्जनान् ज्येष्ठान् वाथ पराभवानुत विधीन् धात्रेह तान् निर्मितान् ज्येष्ठान् वाथ पराभवानुत विधीन् धात्रेह तान् निर्मितान् किं किं नो ग्रसति प्रिये धनमिदं लोकोत्सवान् प्रेमिकाः किं किं नो ग्रसति प्रिये धनमिदं लोकोत्सवान् प्रेमिकाः सर्वं चार्थवशं जगच्च जगतो दृश्यं च यद्दर्शनम् सर्वं चार्थवशं जगच्च जगतो दृश्यं च यद्दर्शनम् अपरम् प्राणा अर्थमयास्तथेन्द्रियगणाश्चेतश्च कास्तीह यत् प्राणा अर्थमयास्तथेन्द्रियगणाश्चेतश्च कास्तीह यत् भोज्यं पेयमथो अनन्यगतिकं चित्तत्रयं तद्गुणाः भोज्यं पेयमथो अनन्यगतिकं चित्तत्रयं तद्गुणाः चूष्यं लेह्यमथेयभावगमितं दुःखं सदा प्रेमिणः चूष्यं लेह्यमथेयभावगमितं दुःखं सदा प्रेमिणो मृत्युर्वापि च जीवनं प्रियसखोऽर्थैर्वर्तते भूतले मृत्युर्वापि च जीवनं प्रियसखोऽर्थैर्वर्तते भूतले अन्तिमं पृथ्वी कूपतडागसिन्धवैवे वायुर्नगोऽग्निर्नभो पृथ्वी कूपतडागसिन्धवैमे वायुर्नगोऽग्निर्नभो विद्युन्मेघगणा जलांसवैवे इमे सूर्योऽथवा चन्द्रमाः विद्युन्मेघगणा जलांशवैवे सूर्योऽथवा चन्द्रमाः भक्तिर्भागवती तथा च विविधा यज्ञाङ्गकास्ताः क्रियाः भक्तिर्भागवती तथा च विविधा यज्ञाङ्गकास्ताः क्रियाः सर्वेऽर्थैः परिरक्षिता इति धिया लोकोऽर्थगो वर्तते सर्वेऽर्थैः परिरक्षिता इति धिया लोकोऽर्थगो वर्तते भक्तिमयं पद्यमपि अस्ति तदपि श्रावयामि अवशेषः समयः अतः अदृश्यत्वेन पश्यन्तं माधवं द्रष्टुमक्षमम् अदृश्यत्वेन पश्यन्तं माधवं द्रष्टुमक्षमम् संसार दर्शने मग्नं दर्शनं न्यक् करोम्यहम् संसार दर्शने मग्नं दर्शनं न्यक् करोम्यहम् अतः परं दोष दर्शन संतुष्टं लोकं कस्माद्धिकाम्यसि दोषेऽपि क्रोडदं कृष्णं मूढं कस्मान्न काम्यति मा दुःखं देहि मे कृष्ण वर्तिष्ये भक्तिमान् अहम् मा दुःखं देहि मे कृष्ण वर्तिष्ये भक्तिमान् अहम्
कुन्त्या दुःखं जीवितं मां भक्तौ रन्तुं न दास्यति। कुन्त्या दुःखं जीवितं मां भक्तौ रन्तुं न दास्यति। अस्तु, एतावता विरमामि। समेभ्यः प्रणामाः। गुरुवर्येभ्यः प्रणतिपुरस्सरं शुभकामनां विनिवेद्य विरमामि। धन्यवादाः। धन्यवादाः महोदयाः। इदानीं अत्र यदि भट्टराई महाभागाः सन्ति ते सन्ति वा? जी नहीं अथवा अहं प्रस्तौमि इष्टः। गुरुचरणानाम् आज्ञा अपि प्रस्तौमि। अस्तु। ओम ओम ओम। तर्हि चरणेषु मे प्रणतयः। अत्र महाभागाः श्रीमन्तः अस्माकं श्री लाल बहादुर राष्ट्रीय संस्कृत विद्यालयस्य कुलपतयः मान्याः श्रीमन्तवली मनोहर पाठक महाभागाः, पुनश्च ये जन्मदिवसः यदुपलक्ष्य अस्माभिः एषः कविसमवायः आयोजितः, तर्हि श्रीमन्तः प्रोफेसर रमाकान्त शुक्लचरणाः, येऽपि अत्र समुपस्थिताः महाभागाः, सर्वेषामपि यथायथं यथाक्रमम् अहं नामं विनिवेद्य अहम् एकम् अष्टकं मया निर्मितमस्ति। भवतां कृपया अस्य नाम अस्ति नमोष्टकम्। नमो इति तत्र ओम नमो इति नरेंद्र मोदी अस्माकं माननीयः प्रधानमन्त्री महाभागः। तर्हि सर्वप्रथमं तु अस्माकं यः येषां जन्म उत्सवः तेषां चरणयोः मे प्रणामः, पुनः पुनः प्रणतयः। तर्हि इदानीम् अहम् आरभे। नमोष्टकं। नमो इत्युक्ते न नरेंद्र मोदी, माननीयः नरेंद्र मोदी महाभागः। तैः कथं किं कार्यं किं विहितं तत्सर्वम् अहम् अष्टपद्यैः अत्र प्रयत्नं कृतवान् अस्मि। तर्हि भवच्चरणेषु अहं निवेदयामि। प्रथा कथा यथा यथं विभाति भारतस्य मे, जगज्जगत् प्रकाश्यते तथा समस्तमण्डले। नना सुतोरसां कुटुम्बमित्यवैति यो, नमो यथा हि भारते तथा न कोऽपि विश्वके। नमो यथा हि भारते तथा न कोऽपि विश्वके। चराचरे चलाचले चमुश्च मे हि वर्धते, हतो रिपुर्दमैः सदा सुगर्जनैरणे रणे। चराचरे चलाचले चमुश्च मे हि वर्धते, हतो रिपुर्दमैः सदा सुगर्जनैरणे रणे। बले बलं खलस्य कारको नरेन्द्रनायको, बले बलं खलस्य कारको नरेन्द्रनायको। नमो यथा हि भारते तथा न कोऽपि विश्वके। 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 स्थितिर्ममैव भारतस्य दृश्यतेऽर्कवच्च हि, धरा नरेन्द्रवन्दिता सुपूज्यते सुरैः सदा। मतिर्गतिर्धृतिश्च यस्य मन्यते हि जयः। नमो यथा हि भारते तथा न कोऽपि विश्वके। नमो यथा हि भारते तथा न कोऽपि विश्वके। ददाति यो भयं सदा खलाय चाततायिने, ददाति यो भयं सदा खलाय चाततायिने। खलाश्च येन भारते गता हि लङ्लकारिता, विधर्मिणो रसातलं प्रयान्ति यस्य मेधया। विधर्मिणो रसातलं प्रयान्ति यस्य मेधया। नमो यथा हि भारते तथा न कोऽपि विश्वके। नमो यथा हि भारते तथा न कोऽपि विश्वके। पंचमं पद्यम्।
कलासु कौशलं करे करे भवेद्धि भारते कलासु कौशलं करे करे भवेद्धि भारते प्रभासुना प्रतापवांश्चकारयो मुहुर्मुहुः दुरोदराय साधवे ददौ च दण्डमण्डने दुरोदराय साधवे दुरोदरः इति दुष्टः साधु इति सज्जनः दुर्जन सज्जन तयोः दण्डनमण्डनं दण्डनमण्डनपुरस्सरं कथं नमो महाभागाः ते कार्यं कुर्वाणः दुरोदराय साधवे ददौ च दण्डमण्डने नमो यथा हि भारते तथा न कोऽपि विश्वकः तत्कोऽपि विश्वकः तथा न कोऽपि विश्वकः तथा न कोऽपि विश्वकः तथा न कोऽपि निकेतनमिति मन्दिरम् अस्माकं दिव्यं भव्यं श्रीरामचन्द्र चरणां निकेतने छलेन निकेतने वनीकृताः बाबरी निकेतने छलेन यावनीकृताः बाबरी तत्रयोच्यमान पूजकैः शतं च पञ्चवत्सरैः तयोच्यमान पूजकैः अर्पितं स्वरावणम् हलायुधं समर्पितं कृतं कुलं स्वरावणम् नमो यथा हि भारते तथा न कोऽपि विश्वकः नमो यथा हि भारते तथा न कोऽपि विश्वकः नमो गुणस्तु सद्गुणा न दुर्गुणाश्च बाधिता नमो गुणास्तु सद्गुणा न दुर्गुणाश्च बाधिता सदा सुलोक दुर्लभेति कौरवाश्च पाण्डवैः यथा च काशतेऽर्जुनो कलौ कलौ पदे पदे यथा च काशतेऽर्जुनो कलौ कलौ पदे पदे नमो यथा हि भारते तथा न कोऽपि विश्वके नमो यथा हि भारते तथा न कोऽपि विश्वके इदानीम् अन्तिमं पद्यमिदं युगे युगे सम्भवाम्यहम् इति यद् भगवता अस्माभिः प्रतिवचनं प्रदत्तं तदुपरि किञ्चित् मया तत्र गुरुचरणैः निवेदनार्थं कल्पना कृता कथम् अस्माकं यः श्रीकृष्णचरणाः भगवान् श्रीकृष्णः श्रीमद्भगवद्गीतायाम् अहं सम्भवामि युगे युगे इति प्रतिवचनं दत्तवान् तर्हि तद् किञ्चित् विलम्बार्थं कुत्रचित् व्यस्तता कारणतः श्रीकृष्ण भगवन्तः श्रीकृष्णाः न समायातः अतः मोदी महोदयमत्र प्रेषितवन्तः अत्र टेकितवन्तः कथं मया कल्पितमिदं युगे युगे भवाम्यहं गदाग्रजेण भाषितम् युगे युगे यत संभवे युगे युगे भवाम्यहं गदाग्रजेण विलम्बो यतः क्वच तस्य चाकुलं भवे क्रियासन्ततं गतिर्भवेदतो हितो टेकितो सततं गतिर्भवेदतो हि टेकितो नमो यथा हि भारते न कोऽपि विश्वकः पुनः किञ्चित् निवेदयामि युगे युगे भवाम्यहं गदाग्रजं विलम्बितो यतः क्वचिच्च तद्भवे प्रियासुरन्ततं गतिर्भवेदतो हि टेकितो न तथा न कोऽपि विश्वके नमो यथा हि भारते तथा न कोऽपि विश्वके तथा न कोऽपि विश्वके तथा न कोऽपि विश्वके तथा न के ओम इति श्री नमोष्टकम् ओम धन्योऽस्मि धन्यवादाः गुरुचरणेषु पुनः पुनः प्रणतयः ओम इदानीम् अस्माकम् एके कवयः
श्रीमन्तः डॉक्टर् ऋषिराजपाठकमहाभागाः। तर्हि ऋषिराजपाठकमहाभागान् अहं निवेदयामि यत् भवन्तो समागत्य कृतवन्तः डॉक्टर् ऋषिराज महाभागाः। जी जी नमोस्तु भगवान्। सर्वेभ्यो प्रणामाः। अस्माकं गुरुवर्याणाम् आचार्याणां सृग्मणि राजराजानां प्रोफेसर् डॉक्टर रमाकान्त शुक्ल महाभागानाम् अद्य जन्मदिवसः वर्तते। तदर्थं मया पद्ये अद्यैव विलिखिते स्तः ते पश्चात् श्रावयिष्यामि। ततः प्राक् अहं प्राक्तनीम् एकां कवितां मत्काव्यगुरवे नमः इत्येतत् शीर्षिकां श्रावयामि। सृग्विणीराजराजाय कवये ललितात्मने सृग्विणीराजराजाय कवये ललितात्मने श्रीरमाकान्तशुक्लाय मत्काव्यगुरवे नमः। दिव्ये वाणी विहारेऽस्मिन् देववाणी विहारिणे दिव्ये वाणी विहारेऽस्मिन् देववाणी विहारिणे काव्यारण्यमृगेन्द्राय मत्काव्यगुरवे नमः। अत्र वाणीविहारे इत्यत्र अर्थद्वयमस्ति। वाणीविहारः अस्माकं गुरूणां निवासः वर्तते। तत्र वाणीविहारः वाण्याः विहारः। अयम् अन्यः अर्थः। काव्यगानेन काव्यामृतं पाययन् सिंहनादेन वीरेरसे स्नापयन् काव्यगानेन काव्यामृतं पाययन् सिंहनादेन वीरेरसे स्नापयन् मातृभूमिं स्तुवन् भाति दिव्यच्छविर्मद्गुरुः श्रीरमाकान्तशुक्लः कविः। यस्य वाणी विहारे नरी नृत्यते नर्तकीव प्रसन्नानना सुन्दरी। यस्य वाणी विहारे नरी नृत्यते नर्तकीव प्रसन्नानना सुन्दरी। देववाणी विलासालसा माधवी देववाणी विलासालसा माधवी राजते सौ रमाकान्तशुक्लः कविः। आचार्याणाम् एकं प्रथितं काव्यमस्ति भाति मे भारतम् इत्येतन्नामकं। तस्य काव्यस्य कः प्रभावः अस्मासु अयं विषयः अत्र वर्ण्यते। भाति मे भारतं यस्य काव्यामृतं स्वादुहृद्यं मनोज्ञं निपीय द्रुतं। भाति मे भारतं यस्य काव्यामृतं स्वादुहृद्यं मनोज्ञं निपीय द्रुतं। काव्यविद्या प्रवेशः स्वतः सम्भवी काव्यविद्या प्रवेशः स्वतः सम्भवी राजते सौ रमाकान्तशुक्लः कविः। आचार्याणां काव्येषु नैकाः सूक्तयः दृश्यन्ते। तासु सूक्तिद्वयं विशिष्य राजते। जीवनं स्वाभिमानेन पूर्णं सदा सत्यनिष्ठा जये लेखनी निर्भया। जीवनं स्वाभिमानेन पूर्णं सदा सत्यनिष्ठा जये लेखनी निर्भया। यस्य काव्ये तथा जीवने दृश्यते यस्य काव्ये तथा जीवने दृश्यते आत्मसौ मद्गुरुः स्वाभिमानी कविः। इदानीम् आर्या वृत्तमाध्यमेन प्रस्तौमि। सुरवाणी जनवाणी कविता वनिता विलासरसिको यः
सुरवाणी जनवाणी कविता वनिता विलास रसिको यः कवयति कविः प्रसन्नोऽसौ शुक्लः क्षीरमाकान्तः राष्ट्रकविरसौ जयताद् भव्यां भारत विभां तन्वन् राष्ट्रकविरसौ जयताद् भव्यां भारत विभां तन्वन् याथार्थ्यं प्रत्यग्रं कवयत्यपि लोकतन्त्रीयं याथार्थ्यं प्रत्यग्रं कवयत्यपि लोकतन्त्रीयं निर्भयताया निकषे सत्ये निष्ठा यदीया वाक् जयति स जयताद्वीरो धीरः शुक्लो रमाकान्तः। अन्तिमं तावत् प्रस्तौमि। अन्तिमेषु पद्येषु अत्र उपमा अलङ्कारः वर्तते। काव्योद्याने रम्ये कुरितमथो विकसितं कविकुसुमम् काव्योद्याने रम्येऽङ्कुरितमथो विकसितं कविकुसुमं पद्मश्रिया विरचयति रविरिव कविता रमाकान्तः पद्मश्रिया विरचयति रविरिव कविता रमाकान्तः नवलधवलशोभा भव्य शब्द प्रसादा आचार्याणां वाणी कीदृशी वर्तते तस्याः चित्रणमस्ति तत्र नवलधवल शोभा भव्य शब्द प्रसादा मधुमय रसधारा पास्त चिंता विषादा नवलधवल शोभा भव्य शब्द प्रसादा मधुमय रसधारा पास्त चिंता विषादा स्वरलयमय गीतिर्मञ्चरम्या प्रतीतिर् स्वरलयमय गीतिर्मञ्चरम्या प्रतीतिर् विलसति कविराजौ श्रीरमाकान्तवाणी विलसति कविराजौ श्रीरमाकान्तवाणी। इदानीं अद्यतनीये द्वे पद्ये प्रस्तूयते। संस्कृत कविकुलकान्त स्वर रस प्रांत भ्रांत प्रशांताद्य संस्कृत कविकुलकान्त स्वर रस प्रांत भ्रांत प्रशांताद्य जनिदिन मंगल काले जयतु रमाकान्त गुरुवर्य। एकाशीतितमे वर्षे स्वागतं भवतां मुदा एकाशीतितमे वर्षे स्वागतं भवतां मुदा जनिवासरमाङ्गल्यं मत्कृतं लसतात् सदा जनिवासरमाङ्गल्यं मत्कृतं लसतात् सदा इति एतत् काव्यं प्रस्तूय वचो विस्तरात् विरमामि। धन्यवादाः। भूयस्यः शुभकामनाः आचार्यवर्येभ्यः जन्मदिवसस्य। धन्योस्मि धन्योस्मि धन्योस्मि। अनुगृहीतोऽस्मि। धन्यवादाः। स्वागतम्। ओम धन्यवादाः भ्रातरः डॉक्टर ऋषिराजपाठक महोदयः। इदानीम् अस्माकं ये अत्र कविसङ्गमे सुकवयः तेषां प्रस्तुतयः अस्माभिः श्रुताः। सम्प्रति कालोऽस्ति अस्माकं विशिष्टादीनां सम्भाषणस्य। तेषु मे निवेदनं यत् कृपया अत्र विशिष्टा डॉक्टर सुरचना त्रिवेदी महाभागाः कवीनां संगमे शुभे सुरचना यो नमो वाङ्मे मातृचरणेषु वन्दनम्। निवेदनमस्ति डॉक्टर सुरचना त्रिवेदी चरणेषु भवत्याः अत्र स्व आशीर्वचोभिः अस्मान् परिप्लावयन्तीति
डॉक्टर सुरचना त्रिवेदी महाभागा। हाँ वत्स जी। जी न युक्ता दृश्यन्ते। साक्षात् प्राज्ञिक पुंगव महोदय से। सम्प्रति कालोऽयं समायातः अस्माकं प्रागुणिकपुङ्गवाः श्रीमन्तो अस्माकं कुलपतयः मान्याः श्रीमान् डॉक्टर मुरली मनोहर एतां वचन अहं विनिवेदये अस्माकं कुलपतिचरणेषु कृपया ते अत्र समागत्य अस्मान् उपकुर्वन्तु स्ववचोभिः विनिवेदयामि। ओम डॉक्टर मुरली मनोहर पाठक। मम ध्वनिः श्रूयते? स्पष्टं श्रूयते वा? जी महोदय श्रूयते। अद्य आचार्य वर्याणां श्री रमाकान्त शुक्ल महाभागानां एकाशीतितमो जन्मदिवसः इति तस्य कृते बहूनि वर्धापनानि अस्मत्पक्षतः दीयन्ते। भवतः प्रार्थना च क्रियते यत् ते अनेनैव प्रकारेण चिरं जीवन्तु इति वारं वारं प्रणम्य भवतः प्रार्थये। अद्य प्रातः कालादेव नानाविधेषु कार्येषु नाना उपवेशनेषु व्यापृत आसम्। इदानीं सद्येव युक्तोऽस्मि कार्याणि विहाय। अतः मानसिकता तादृशी नास्ति, तथापि किञ्चित् मध्ये मध्ये श्रुतिपथमागतं। ततः एकं पद्यं सद्येव किञ्चित् निमेषपूर्वमेव तावत् श्रद्धरा छन्दसि निबद्धं वर्तते। तत्कृते त्रुटयः अपि भवितुमर्हन्ति, यतो हि अस्माकं मनः कुत्र अन्यत्र वर्तते, हृदयम् अत्र वर्तते। सांख्ये योगे च शास्त्रे गहनचितियुतः कर्मनिष्ठो मनीषी, साहित्ये काव्यशास्त्रे विमलमतियुतो लोकशोकापहारी, अन्यान् संप्रेरयन् वै प्रमुदितवदनो देववाणी विहारे, जन्माहन्यद्य दीप्तः कविकुलवलितः श्रीरमाकान्त शुक्लः, जीयात् सर्वत्र भासा कविकुलवलितः श्रीरमाकान्त शुक्लः। अनन्तरं च एका गजलिका गीतिः मम वर्तते। सद्येव वाट्सप् माध्यमेन गोरक्षपुरतः इयं मत्पुरतः समागता। कथयस्व हे भामे इति शीर्षकं वर्तते गलज्जलिकाया एतस्याः। आदौ शृङ्गारः कथं भक्तिरसे परिवर्तते इति पश्यन्तु भवन्तः। कथयस्व हे भामे। कथं मौनं धृतं किमुचिन्त्यते कथयस्व हे भामे, कथं मौनं धृतं किमुचिन्त्यते कथयस्व हे भामे, करोम्यथ किं मुधा ननु चेतसा कथयस्व हे भामे, करोम्यथ किं मुधा ननु चेतसा कथयस्व हे भामे, अकस्मात् किं विषणा दृश्यसे प्रतिभाति मे सम्यक्, अकस्मात् किं विषणा दृश्यसे प्रतिभाति मे सम्यक्, प्रयासः को नु संधेयो मया कथयस्व हे भामे, प्रयासः कोत्र संधेयो मया कथयस्व हे भामे,
कथं मौनं धृतं किमुचिन्त्यते कथयस्व हे भामे। इतो दृष्टं ततो दृष्टं बहिर्दृष्टं पुनर्दृष्टम्। इतो दृष्टं ततो दृष्टं बहिर्दृष्टं पुनर्दृष्टम्। कदा मे दृष्टि निक्षेपो भवतु कथयस्व हे भामे। कदा मे दृष्टि निक्षेपो भवतु कथयस्व हे भामे। कथं मौनं धृतं किमुचिन्त्यते कथयस्व हे भामे। इदानीं रक्षकाये सन्ति ते रक्षा विनिर्मुक्ता। इदानीं रक्षकाये सन्ति ते रक्षा विनिर्मुक्ता। अतः कर्माणि किं हृदयेन वै कथयस्व हे भामे। अतः कर्माणि किं हृदयेन वै कथयस्व हे भामे। यं मे दूरवाणी यदा वार्तां कर्तुम् इच्छामि तदा किं भवति। यं मे दूरवाणी सन्ततं वादां वृथा कुरुते। यं मे दूरवाणी सन्ततं बाधां वृथा कुरुते। यथा स्याः शोधनं भूयात् तथा कथयस्व हे भामे। यथा स्याः शोधनं भूयात् तथा कथयस्व हे भामे। कथं मौनं धृतं किमुचिन्त्यते कथयस्व हे भामे। जगच्चैतत् सदा दावानलैः सन्दह्यमानं नो। जगच्चैतत् सदा दावानलैः सन्दह्यमानं नो। चिरं शान्तिः समागच्छतु यथा कथयस्व हे भामे। चिरं शान्तिः समागच्छतु यथा कथयस्व हे भामे। अनाचारा दुराचारा कदाचाराश्च दिग्व्याप्ता। अनाचारा दुराचारा कदाचाराश्च दिग्व्याप्ता। विनाशः सत्वरं येषां कथं कथयस्व हे भामे। विनाशः सत्वरं येषां कथं कथयस्व हे भामे। कथं मौनं धृतं किमुचिन्त्यते कथयस्व हे भामे। इदानीं केचिदेव जना भगवतः सेवने लग्ना। इदानीं केचिदेव जना भगवतः सेवने लग्ना। समे कुर्वन्तु भक्तिं तद् यथा कथयस्व हे भामे। समे कुर्वन्तु भक्तिं तद् यथा कथयस्व हे भामे। शुभा नीतिः शुभा गीतिः शुभा प्रीतिश्च सर्वेषाम्। शुभा नीतिः शुभा गीतिः शुभा प्रीतिश्च सर्वेषाम्। हृदि स्थे कोटरे भूयात् कथं कथयस्व हे भामे। हृदि स्थे कोटरे भूयात् कथं कथयस्व हे भामे। कथं मौनं धृतं किमुचिन्त्यते कथयस्व हे भामे। जना आत्मानुरक्ता भावयुक्ता प्रेम संपृक्ता। जना आत्मानुरक्ता भावयुक्ता प्रेम संपृक्ता। भवेयुस्तत् कथं प्रीत्या मुदा कथयस्व हे भामे। भवेयुः तत्कथं प्रीत्या मुदा कथयस्व हे भामे। कथं मौनं धृतं किमुचिन्त्यते कथयस्व हे भामे। अंतिमं तावत् पद्यम्। भवत्यै चार्पिता रचना मदीया साम्प्रतं वामे। हे वामे। भवत्यै चार्पिता रचना मदीया
साम्प्रतं वामे किमस्या भावि भूयाद् भाविकं कथयस्व हे भामे किमस्या भावि भूयाद् भाविकं कथयस्व हे भामे कथं मौनं धृतं किमुचिन्त्यते कथयस्व हे भामे करोम्यथ किमुधा ननु चेतसा कथयस्व हे भामे कथं मौनं धृतं किमुचिन्त्यते कथयस्व हे भामे इति शं वाह, न पुनः जन्मदिवसस्य शुभकामनाः मत्पक्षतः भवच्चरणयोः दीयन्ते स्वीक्रियन्तां प्रणामाः। ओम धन्यवादाः महाभागाः। कथयस्व हे भामिनि अहो काव्यं भवतां वयं धन्याः स्वात्मानं मन्यामहे भवत्काव्यं श्रुत्वा। इदानीम् अस्माकं मध्ये ये ब्रह्मरूपेण संस्थिताः महाभागाः श्रीमन्तः डॉक्टर श्री निरंजन मिश्र महाभागाः श्री निरंजन मिश्र महाभागाः एते महान्तो साहित्यकाराः साहित्यशास्त्रे काव्यशास्त्रे विचक्षणाः श्रीमहोदयानां चरणेषु श्रीचरणेषु अहं प्रणतिपुरस्सरं निवेदयामि। भवन्तो अत्र स्व अवधांसि अस्मभ्यं प्रदायवन्तः अनुगृह्णन्तु डॉक्टर श्री निरंजन मिश्र महाभागाः। इदानीं कविगोष्ठ्याम् अस्यां समुपस्थितानां विद्वत्तल्लजानां पुरतः सादरं प्रणामाञ्जलिं वितरामि। यतो हि अद्य तादृशं शुभं दिनमस्माकं, यतो हि येषां जन्मदिनस्यायव अवसरः तेषां कीर्तिपताका न केवलं स्वदेशे अपितु सम्पूर्णे विश्वे विराजते। तेषां महोदयानां विषये किमपि कथनं केवलं सूर्याय दीपदानम्। यतो हि तेषां कीर्तिपताका स्वयमेव विश्वे वर्तते, सर्वे जानन्ति एव। एतेषां महोदयानां यदि गुणकीर्तनं मादृशानां जनानां वचसा भवेत् तर्हि कीदृशी स्थितिः स्यात् तदेव उपस्थापयामि पद्यद्वयेन, ततः एकां कवितां प्रस्तोष्यामि। महोदयस्य कीर्तने मदीयवाक्यबन्धनम् पयोधिवारिवर्धने शरद्घनस्य वर्षनम्। महोदयस्य कीर्तने मदीयवाक्यबन्धनम् पयोधिवारिवर्धने शरद्घनस्य वर्षनम्। वसन्तमानिनी मनोविनोदने सुमार्पणम् वसन्तमानिनी मनोविनोदने सुमार्पणम्। सदाशिवप्रसादनाय हेमभूषणार्पणम् सदाशिवप्रसादनाय हेमभूषणार्पणम्। वराटिका प्रलोभनेन सिन्धुजा विमोहनम्। विकस्वरेण रागिनी विनायकस्य वन्दनम्। मृणालसूत्रगुम्फनेन मत्तदन्तिबन्धनम्। स्खलद्गिरास्वरेश्वरी प्रसादनाय मङ्गलम्। स्खलद्गिरास्वरेश्वरी प्रसादनाय मङ्गलम्। अतः एतेषां विषये किमपि कथनम् अस्मादृशानां कृते समुचितमपि नास्ति। इदानीम् एतेषां कवितां निशम्य कवितां प्रति यः भावः
उदितः तेनैव भावेन कवितां स्तौमि प्रार्थये च तां कवितां यत् एतेषां श्रीमतां श्रीमुखात् गलन्निर्झरीवज्जा कविता निःसृता भवति तादृशी एव कविता समेषां मुखान् निःसृता भवेत् भारतेऽस्मिन्। अतः प्रार्थये कवितां तां यत् अयि कविते त्वामेव नमामि यत् समेषां मुखे चिरं स्थानं ददातु इति। कविता स्तुति नामधेया ऐसा कविता प्रस्तूयते। अयि कवि मानस भाव जलैरभिसिंचित भूमि तलादुदिते मधुपवनाहति कंपित पत्र मिसा ध्वनि भेद विबोध रते मधुकर गुंजन गुंजित दिव्य सुमस्तव कारसिते लतिके जय जय है जन जीवन दर्शन तत्व निरूपिणी सत्कविते जय जय है जन जीवन दर्शन तत्व निरूपिणी सत्कविते। बहुत शोभन। अयि कवि कल्पित नंदन कानन भूति विधायिनी कल्पलते विविध विधार्थ पलास सुसज्जित शब्द महीरुह कंदलते त्रिगुण निबंधन बद्ध पदावली संघटिताद्भुत गात्र वरे जय जय है जन जीवन दर्शन तत्व निरूपिणी सत्कविते जय जय है जन जीवन दर्शन तत्व निरूपिणी सत्कविते। नव नव भाव रसाल समुत्थ रस प्रिय कोकिल कंठ रवे नव नव भाव रसाल समुत्थ रस प्रिय कोकिल कंठ रवे हरिपद वारि समुच्छल दब्ज मनोरम कांति कलाप धरे मलयज बात समुद्धृत केसर राग विरंजित भूति धरे जय जय है जन जीवन दर्शन तत्व निरूपिणी सत्कविते उपमिति धारिणी उपमिति भूषण धारिणी तत्कृत नृत्य विकार विलास रते मधुरब कंकण किंकिणी नूपुर नाद निनादित दिन निकरे कुसुम विनिर्मित शस्त्र वरे खल मर्म विभेदन धर्म धरे कुसुम विनिर्मित शस्त्र वरे खल मर्म विभेदन धर्म धरे जय जय है जन जीवन दर्शन तत्व निरूपिणी सत्कविते श्रुतिधर नंदिनी शिष्ट विलासिनी बुध जन चित्त विनोद करे अबुध विबोधिनी सन्मति हासिनी नस्वर मान विकार हरे मृदुदल बल्लरी भाव सुमांजलि शब्द तरंगिणी लास्य रते जय जय है जन जीवन दर्शन तत्व निरूपिणी सत्कविते। अंतिम पद्यमिदं विविध कलामयी काव्य विभामयी करुण विहारिणी वाक्य रते सरस तरंगिणी ताप विभंजिनी मानस कल्मष भार हरे कवि कुल मानिनी
कवि कुल मानिनी सन्मति मानिनी दुर्मति शोषिणी दिव्य विभे कवि कुल कामिनी सन्मति मानिनी दुर्मति शोषिणी दिव्य विभे जय जय हे जन जीवन दर्शन तत्व निरूपिणी सत्कविते जय जय हे जन जीवन दर्शन तत्व निरूपिणी सत्कविते। नमो नमः कवितायै नमो नमः तेषां महोदयानां श्रीचरणयोः ज्येष्ठामद्य जन्मदिनम् अहं प्रार्थये जटाधरं शिवशङ्करं यत् चिरकालं यावत् वत्सरशतमपि न ब्रूमः इदानीं ततोप्यग्रे एतेषां श्रीमतां जन्मदिनम् अभिलक्ष्य समेषां संघटनं स्यात् अस्माकं कृते मंगलावसरः पुनः पुनः आगच्छेत् येन वयं सर्वे कृतार्थाः भवेम। श्रीमतां सर्वगुणगरिष्ठानां सम्मानेन किं सम्मानं विभूषितं भवति भवतां चरणयोः आगत्य अतः तादृशानां श्रीचरणानां चरणयोः सादरं प्रणामाञ्जलिं वितरन् स्वकीयं वाक्यं विरमामि। नमो नमः। धन्योस्मि। ओम धन्याः वयं भवद्वचोभिः। ओम जन्मदिनमिदम् अयि महोदय तन्तनोतु ते तन्तनोतु हि सर्वदा मुदं प्रार्थयामहे भवशतायुषि ईश्वरः सदा भवन्तं रक्षतु इति परमात्मनः चरणेषु प्रणम्य पुनश्च भवत्सु विनिवेदयामि यत् कृपया भवन्तः स्ववचोभिः अस्माकं सर्वेषामपि ये अत्र युवकवयः पुनश्च ये अस्माकम् अतिथयः तेषां सर्वेषां कृतेपि आशीर्वचांसि वितरन्तु इति अहं विनिवेदयामि। डॉक्टर रमाकान्त शुक्ल महाभागाः पद्मश्रियः। ओ जी ओ मया तु केवलं सर्वेषां चरणयोः प्रणिपात पुरस्सरं स्वधन्यता एव निवे वायं जनः क्वचात्र भवन्तः किन्तु यथा कदाचित् समुद्रस्य समुद्रजलेन अभिषेको भवति गंगाजलेन अभिषेको भवति किन्तु कदाचित् यदा षष्ठीव्रत काले वीथिष्वेव सरोवरं निष्पाद्य तत्रैव भवति तस्य परमात्मनः जलरूपिणः वन्दनं तथैव अस्मिन् गर्तपि भवद्भिः तथैव औदात्यं समर्प्यते इति धन्यता अस्य जनस्य। एवमेव भवन्तः सत्कवयः यशस्विनः सन्तः भारतभुवं सेवन्तां भवतां वाणी अत्र जनतासु तेजस्वितां प्रदीप्तां कुर्यात् इति अहं कामये। पुनश्च कवीन् संलक्ष्य मया पद्यद्वयं भाति मे भारतम् इत्यत्र लिखितम् आसीत् 40 वर्षप्रायाणि पूर्वं। तदेव पद्यद्वयम् इदानीमपि श्रावयितुम् अनुमतिमीये। यत्कवीनाङ्गणैरस्ति संशोभितम् यच्च वैज्ञानिकानाङ्गणैराजितम् यस्य सङ्गीतकारा जगद्विश्रुतः भूतले भाति तन् मामकं भारतम्। बुद्बुदा नृपा यत्र यातालयम् बुद्बुदा नृपा यत्र यातालयम्
यत्र वेद्वान् कवेश्चामरो राजते यत्र चेष्टं यशो नैव देह प्रभा भूतले भाति तन्मामकं भारतम्। एतैरेव शब्दैः अहं प्रणमामि अध्यक्षपादान् मुख्यातिथि महाभागान् विशिष्टातिथि महाभागाः पुनश्च उद्घाटन विधायिनः आचार्य महावीर प्रसादान् संचालकान् रविदत्त शर्मा महाभागान् आयोजकान् वत्स देशराज महाभागान् पुनश्च सत्कवीन् सर्वानपि विमांशु गौड़ ऋषिराज सुधाजी श्रुति कानिटकर प्रभृतीन् सर्वान् अपि कवीन् अहं सादरं वन्दमानः आत्मनः धन्यतां पुररीकरोमि। एवमेव भवताम् आशीर्भिः अयं जनः पुनरपि वर्धताम्। ये कवयः कारणवशात् अत्र न आगता ते अपि सादरं वन्द्यन्ते। ये श्रोतारः दर्शकाश्च अत्र सम्मिलिता आसन् ते सर्वे अपि मया सादरं नूयन्ते। नमो नमः, प्रणामः, वन्दनानि, धन्यवादाः। धन्यवादाः। इदानीं वत्स देशराज भ्राताः भवन्तः अत्र कृपया समागत्य सर्वेषामपि समागतानां धन्यवाद अर्पणं कुर्वन्तु इति निवेदयामि। अनुज वत्स देशराज। अथ अस्ति अवकाशाभारवाचनस्य अस्माकम् आमन्त्रणम् आकल्य समागतानाम् इह पण्डितानां कवीश्वराणां भवतां समेषां सुधन्यवादान् परितो ब्रवीमि। धन्यवादाः। साधु सम्मेलनं स्थितं साधु पुनः प्रणामः। नमः सर्वेभ्यः। नमो नमः, धन्यवादः। इदानीम् अहं पूर्णतामन्त्रेण पुनश्च कल्याणमन्त्रेण एतत् कार्यक्रमं सम्पादयामि। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। नमः सर्वेभ्यः, नमो गुरुभ्यः। ओम।